अथर्ववेदे प्रथमाष्टके तृतीयोऽध्यायः। ॐ एतायामोपगव्यन्त इन्द्रमस्माकं सुप्रमतिं वावृधाति अनामृणः कुविदादस्य रायो गवाङ्केतं परमावर्जते नः उपेदहन्धनदामप्रतीतं जुष्टान्नश्येनो वसतिं वदामि इन्द्रन्नमस्यन्नुपमेभिरर्कैर्यस्तोतृभ्यो हव्यो अस्ति यावन् निसर्वसेन निषुधीङ्ग्रसक्तसमर्योगा अजति यस्य वष्टि चोष्कूयमाण इन्द्रभूरिवामं मापणिर्भूरस्मदधिप्रवृद्ध वधीर्यस्युन्धनिनं घनेनङ्गेकश्चरन्नुपशाकेभिरिन्द्र धनोरधिविषुणक्ते व्यायन्न यज्वानः सनकाः प्रेतिमीयुः पराजिच्छीर्षावृजुस्त इन्द्रायज्वानो यज्वभिः स्पर्धमानाः प्रयद्दिवो हरिवस्थातरुग्रनिरौ व्रताङ्गधमो रोदस्योः अयुयुत्सन्ननवद्यस्य सेनामयातयन्त क्षितयो नवग्वाः वृषायुधो नवध्रयो निरष्टाः प्रवद्भिरिन्द्राच्चितयन्त आयन् त्वमेतान्द्रुदतो जक्षतश्चायोधयो रजस इन्द्रपारे अवादहो दिव आदस्युमुच्चाप्रसुन्वतस्तु वतः शंसमावह चक्राणासः परेणहं पृथिव्या हिरण्येन मणिना शुम्भमानाः न हिन्वानासस्तितिरुस्त इन्द्रं परिस्पशो अदधात् सूर्येण पर्यदिन्द्ररोदसी उभे अबुभोजीर्महिना विश्वतस्वीम् अमन्यमानाम् अभिमन्यमानैर्निर्ब्रह्मभिरथमोदस्युमिन्द्र न ये दिवः पृथिव्या अन्तमापुर्णमायाभिर्धनदाम् पर्यभूवन् युजम् वज्रम् वृषभश्चक्र इन्द्रो निर्ज्योतिषातमसोगा अदुक्षत् अनुस्वधामक्षरन्नापो अस्यावर्धत मध्यानाव्यानाम् सध्रीचीनेन मनसातमिन्द्रवोजिष्ठेन हन्मनाहन्नभिद्योन् न्याविध्यति देविशस्य दृढाविशृङ्गिणमभिनच्छुष्णमिन्द्राः यावत्तरो मघवन्यावदोजो वज्रेण शत्रुमवधीः पृतन्युम् अभिसिद्धो अजिगादस्य शत्रून्वितिग्मेन वृषभेणापुरोभेत् संवज्रेण सृजद्वृत्रमिन्द्रः प्रस्वाम् मतिमतिरच्छाशदानः आवः कुत्समिन्द्र यस्मिन् चाकन्द्रावो युज्यम् वृषभम् दशद्युम् शभच्युतो रेणुर्नक्षतद्यामुच्छ्वैत्रेयो नृषाह्यायतस्थौ आवश्यमम् वृषभम् दुग्र्यासु क्षेत्रदेशे मघवञ्चित्र्यङ्गाम् ज्योक्चिदत्र तस्थिवांसो अक्रञ्छत्रो यतामधरा वेदनाकः त्रिश्चिन्नो अद्या भवतन्न वेदसा विभुर्वाञ्याम उतरातिरश्विना युवोर्हि यन्त्रम् हिम्येव वाससोऽभ्याजम् सेन्या भवतम् मनीषिभिः त्रयः पवयो मधुवाहने रथे सोमस्य वेनामनुविश्व इद्विदुः त्रयस्कम्भासस्कभितास आरभेत्रिर्नक्तै याथस्त्रिर्वश्मिना दिवा समाने अहन्त्रिरवद्यगोहनात्रिरद्य यज्ञम् मधुना मिमिक्षतम् त्रिर्वाजवतीरिशो अश्विना युवन् दोषा अस्मभ्यमुषसश्च बिन्वतम् त्रिर्वर्तिर्यातन्त्रिरनूरते जनेत्रिः सुप्राव्ये त्रेधेव शिक्षतम् त्रिर्नान्द्यम् वहतमश्विना युवन्त्रिः पृक्षो अस्मे अक्षरेव पिन्वतम् त्रिर्नो रयिम् वहतमश्विना युवन्त्रिर्देवता त्रिरुतापतन्धियाः त्रिः सौभगत्वम् त्रिरुतश्रवांसि नस्त्रिष्ठम् वांसूरे दुहितारुहद्रथम्
त्रिर्नो अश्विनादिव्यानि भेषजा 3 पार्थिवानि त्रिरुदत्तमद्भ्यः ओमानम् संयोर्ममकाय सूनवे 3 धातु शर्म वहतम् शुभस्पति त्रिर्नो अश्विनाय जता दिवे दिवे परित्रिधातु पृथिवीमशायतम् तिस्रो नासत्यारथ्या परावत आत्मेव वातस्वसराणि गच्छतम् त्रिरश्विना सिन्धुभिः सप्तमात्रभिस्त्रय आहावास्त्रेधा हविष्कृतम् तिस्रः पृथिवीरुपरि प्रवादिवो नाकम् रक्षेथेद्युभिरक्तुभिर्हितम् क्वा त्रिचक्रात्रिव्रतो रथस्य क्वा अत्रयो बन्धुरो ये सनीलाः कदा योगो वाजिनो रासभस्य येन यज्ञन्नासत्योपयाथः आनासत्यागच्छतम् हूयते हविर्मध्वः पिबतम् मधुपेभिरासभिः युवोर्हि पूर्वम् सवितोषसोरथमृतानि चित्रम् घृतवन्तमिष्यति आनासत्यात्रिभिरेकादशैरिह देवेभिर्यातम् मधुपेयमश्विना प्रायुस्तारिष्टम् नीरपांसि वृक्षतम् सेधतम् वेशो भवतम् स चाभुवा आनो अश्विना त्रिव्रता रथेनार्वाञ्चम् रयिम् वहतम् सुवीरम् शृण्वन्ता वामवसेजो हवीमि वृधे च नो भवतम् वाजसातौ ह्वयाम्यग्निम् प्रथमम् स्वस्तये ह्वयामि मित्रावरुणा विहावसे ह्वयामि रात्रीम् जगतो निवेशनीम् ह्वयामि देवम् सवितारमूतये आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सवितारथेना देवो याति भुवनानि पश्यन् याति देवः प्रवता यात्युद्वता याति शुभ्राभ्याम् यजतो हरिभ्याम् आदेवो याति सविता परावतोपविश्वा दुरिता बाधमानः अभिवृतम् कृशनैर्विश्वरूपम् हिरण्यशम्यम् यजतो बृहन्तम् आस्थाद्रथम् सविता चित्रभानुः कृष्णारजांसि कविशीम् दधानः विजनाञ्छ्यावाश्चितिपादो अक्षन् रथम् हिरण्यप्रभुगम् वहन्तः शश्वद्विषः सवितुर्दैव्यस्योपस्थे विश्वा भुवनानि तस्थुः तिस्रोऽद्यावः सवितुर्द्वा उपस्थाम् एकायमस्य भुवने विराशाट् आणिन्नरथ्यममृताधितस्थुरिह ब्रवीतु य उतच्चिकेतत् विसुपर्णो अन्तरिक्षाण्यक्षद्गभीरवेपासुरः सुनीथः वेदानीम् सूर्यः कश्चिकेतकतमान्द्याम् रश्मिरस्याततान अष्टौ व्यक्षत्ककुभः पृथिव्या स्त्रीधन्वयोजना सप्तसिन्धून् हिरण्याक्षः सविता देव आगाद्दधद्रत्नादाशुषे वार्याणि हिरण्यपाणिः सविता विचर्षणिरुभेद्या वा पृथिवी अन्तरीयते अपामीवाम् बाधते वेति सूर्यमभिकृष्णेन रजसाद्यामृणोति हिरण्यहस्तो असुरः सुनीथः सुमृळीकः स्वमाङ्यात्वर्वाङ् अपसेधन् रक्षसो यातु धानानस्थाद्देवः प्रतिदोषम् गृणानः ये ते पन्थाः सवितः पूर्यासो रेणवः सुकृता अन्तरिक्षे तेभिर्नो अद्य पथिभिः सुगेभिरक्षा च नो अधि च ब्रूहि देव प्रवो यह्वम् पुरूणाम् मिषान् देवयतीनाम् अग्निम् सूक्तेभिर्वचोभिरीमहेयम् सीमिदन्य ईलते जनासो अग्निम् दधिरे सहोवृथम् हविष्मन्तो विधेमते सत्त्वन्नो अद्य सुमना इहाविता भवाजेषु सन्त्या प्रत्वा दूतम् वृणीमहे होतारम् विश्ववेदसम् महस्ते सतो विचरन्त्यर्चयो दिवि स्पृशन्ति भानवाः
देवासस्त्वा वरुणो मित्रो अर्यमासम् दूतम् रत्नमिन्धते विश्वम् सो अग्ने जयति त्वया धनय्यस्ते ददाशमर्त्याः मन्द्रो होता गृहपतिरग्ने दूतो विशामसि त्वे विश्वासङ्गतानि व्रता ध्रुवायानि देवा अकृण्वत त्वे इदग्ने सुभगे यविष्ठ विश्वमाहूयते हविः सत्वन्नो अद्य सुमना उतापरम् यक्षि देवान् सुवीर्या तङ्घे मित्थानमस्मिन उपस्वराजमासते होत्राभिरग्निम् मनुषः समिन्धते तिथिर्वांसो अतिश्रिधाः घ्नन्तो वृत्रमतरन्द्रोदसी अप उरुक्षयाय चक्रिरे भुवत्कण्वे वृषाद्युम्न्याहुतः क्रन्ददश्वो गविष्टिषो संसीदस्व महाङ्गसि शोचस्व देववीतमः विधूपमग्ने अरुषम् वियेध्य सृज प्रशस्तदर्शतम् यन्त्वा देवासो मनवे दधुरिह यजिष्ठम् हव्यवाहन यङ्कण्वो मेध्यातिथिर्धनस्पृतम् यम् वृषायमुपस्तुतः यमग्निम् मेध्यातिथिः कण्व ईहऋतादधि तस्य प्रेषोदीदियुस्तमिमारुतस्तमग्निम् वर्धयामसि रायस्फूर्ध्विस्वधावोऽस्ति हितेऽग्ने देवेष्वाप्यम् त्वम् वाजस्य श्रुत्यस्य राजसि स नो मृळमहाङ्गसि ऊर्ध्व ऊष्ण ऊतये तिष्ठा देवो न सविता ऊर्ध्वो वाजस्य सनिताय दञ्जिभिर्वाघद्भिर्विह्वयामहे ऊर्ध्वो नः पाह्यम् हसोनिकेतुना विश्वम् समत्रिणन्दः कृधीन ऊर्ध्वाञ्चरथाय जीवसे विदा देवेषु नोदुवाः पाहि नो अग्ने रक्षसः पाहि धूर्तेररावणः पाहि रीषत उत वाजिघांसतो बृहद्भानो यविष्ठ्य घनेव विश्वग्विजह्य रावणस्तपुर्जम् भयो अस्मदृक् यो मर्त्यः शिशीते अत्यक्तुभिर्मानः सरिपुरीशत अग्निर्वौने सुवीर्यमग्निः कण्वाय सौभगम् अग्निः प्रावन्मित्रोतमेध्यातिथिमग्निः साता उपस्तुतम् अग्निना तुर्वशंयतुम् परावर उग्रादेवम् हवामहे अग्निर्नयन्नववास्त्वम् बृहद्रथम् दुर्वीरिन्दस्य वेसहाः नित्वामग्ने मनुर्दधे ज्योतिर्जनाय शश्वते दीनेऽथ कण्वऋतजातवुक्षितो यन्नमस्यन्ति कृष्टयाः त्वेषासो अग्नेरमवन्तो अर्चयो भीमासो न प्रतीतये रक्षस्विनः सदमिद्यातुमावतो विश्वम् समत्रिणन्दः क्रीडम् वश्यर्धो मारुतमनर्वाणम् रथे शुभम् कण्वा अभिप्रगायत ये पृषतीभिररिष्टिभिः साकम् वाशीभिरञ्जिभिः अजायन्तः स्वभानवः इहेव शृण्वतेषाङ्कशाहस्तेषु यद्वदान् नियामम् चित्रमृञ्जते प्रपश्यर्धाय हृष्वये त्वेषद्युम्नाय शुष्मिने देवत्तम् ब्रह्म गायत प्रशंसागोष्वघ्न्यम् क्रीडम् यच्छर्धो मारुतम् जम्भेरसस्य वावृधे को वो परिशिष्ठ आनरो दिवश्चग्मश्च धूतयः यत्सेमन्तन्नधूनुथ निवो यामायमानुषो तत्र उग्राय मन्यवे जिहीतपर्वतो गिरिः येषामज्मेषु पृथिवीजुजुर्वाम् इव विष्पतिः भियायामेषु रेजते स्थिरम् हि जानमेषाम् वयो मातुर्निरेतवे यत्सेमनुद्विताशवाः उदुत्येषु नभो गिरः काष्ठा अज्मेष्वत्नत वाश्ला अभिज्ञुयातवे त्यञ्चिद्घा दीर्घम् पृथुम् विहो न पातमवृध्रम् प्रत्यावयन्ति यामभिः मरुतो यद्धवो वलञ्जनाङ्गचुच्यवीतन गिरीन्द्रचुच्यवीतन यद्धयान्ति मरुतः संहब्रुवते ध्वन्ना शृणोति कश्चिदेषाम् प्रयातशीभमाशुभिः सन्ति कण्वेषु गोदुवाः तत्रोषुमादयाध्वै
अस्ति हिष्मामदाय वस्मसिष्मा वयमेषाम् विश्वम् चिरायुर्जीवसे कद्धनूनम् कधप्रियः पिता पुत्रम् न हस्तयोः दधिद्वे वृत्तबर्हिषः क्व नूनम् कद्वो अर्थम् गन्ता दिवो न पृथिव्याः क्व वो गावो न रण्यन्ति क्व वः सुम्नानम् व्यांसि मरुतः क्व सुविता वो विश्वानि सौभगा यद्योऽयम् वृष्णिमातरो मर्ता सस्यातना स्तोतावो अमृतः स्यात् मा वो मृगो न यवसे चरिता भूतजोष्यः पथा यमस्य गादुपा मोषुणः परा निरतिर्दुर्हणावधीत् पदीष्टतृष्णया सह सत्यम् द्वेषा अमवन्तो धन्वञ्चिदा रुद्रिया सह मिहम् कृण्वन्त्यवाताम् वाश्रेव विद्युन्मिमाति वत्सन्न मातासि शक्ति यदेषाम् वृष्टिरसर्जि दिवा चित्तमः कृण्वन्ति पर्जन्येनोदवाहेन यत्पृथिवीम् युन्दन्ति अधस्वनान् मरुताम् विश्वमासद्मपार्थिवम् अरेजन्तप्रमानुषाः मरुतो वीळुपाणिभिश्चित्रारोधस्वतीरनो ह्याते मखिद्रयामभिः स्थिरावः सन्तु नेमयोरथा अश्वास एषाम् सुसंस्कृता अभीशवः अच्छा आवदातना गिराजरायै ब्रह्मणस्पतिम् अग्निम् मित्रम् न दर्शतम् मिमीः श्लोकमास्ये पर्जन्य इव ततनः गायगायत्र मुख्यम् वन्दस्व मारुतम् गणम् त्वेषम् पनस्युमर्किणम् अस्मे वृद्धा असन्निहा प्रयदित्था परावतः शोचिर्नमानमस्यथ कस्य क्रत्वा मरुतः कस्य वर्पसाकञ्याथकम् हधूतयः स्थिरावः सन्त्वायुधा पराणुदे वीळो उत प्रतिष्कभे युष्माकमस्तु तविषीपनीयसीमामर्त्यस्य मायिनाः पराहयत्स्थिरम् हथ नरो वर्तयथा गुरो व्याथनवनिनः पृथिव्या व्याशाः पर्वतानाम् न हि वः शत्रुर्विविदे अधिद्य विन भूम्याम् रिषादसः युष्माकमस्तु तविशीतना रुद्रासो नोचिदाधृषे प्रवेपयन्ति पर्वतान् विविञ्चन्ति वनस्पतीन् प्रो आरतमरुतो दुर्मदा इव देवासः सर्वयाभिषाम् उपोरथेषु पृषतीरयुग्धम् वृष्टिर्वहति रोहितः आवो यामाय पृथिवी चिदश्रोदबीभयन्तमानुषाः आवो मक्षूतनायकम् रुद्रा अवो वृणीमहे गन्ता नूनन्नो वसा यथा पुरेत्था कण्वाय बिभ्युषे युष्मेषितो मरुतो मर्त्येषित आयो नो अभ्व ईशते वितम् युयोदशवसाव्योजसा वियुष्माकाभिरूतिभिः असामिः प्रयज्य वः कण्वन् ददप्रचेतसः असामिभिर्मरुत आन ऊतिभिर्गन्ता वृष्टिन्न विद्युताः असाम्योजो बिभृथा सुदानवोऽसामिधूतयः शवाः ऋषिद्विषे मरुतः परिमन्य परिशुन्न सृज तद्विषम् उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्त्वेमहे उपप्रयन्तु मरुतः सुदानव इन्द्रप्राशोर्भवास च त्वामिद्धि सहसस्पुत्रमर्त्य उपब्रूते धने हिते सुवीर्यम् मरुत आश्वश्यन्दधीतयो व आचके प्रैतु ब्रह्मणस्पतिः प्रदेव्येतु सूनृता अच्छावीरन्नर्यम् पङ्क्तिराधसम् देवा यज्ञन्नयन्तु नः यो वाघते ददाति सूनरम् वसुसधत्ते अक्षितिश्रवाः तस्मा इळाम् सुवीरामायजामहे सुप्रतोर्तिमनेहसम् प्रनूनम् ब्रह्मणस्पतिर्मन्त्रम् वदत्युक्थ्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवा ओकांसि चक्रिरे
तमिद्वोचेमा विदथेषु शम्भुवम् मन्त्रम् देवा अनेहसम् इमाम् च वाचम् प्रतिहर्यथा नरो विश्वे द्वामावो अश्नवत् को देवयन्तमश्नवज्जनम् को वृत्तबर्हिषम् प्रप्रदाश्वान् पस्त्याभिरस्थितान् तर्वावत्क्षयम् दधे उपक्षत्रम् वृञ्चीतहन्ति राजभिर्भये चित्सुक्षितिम् दधे नास्य वर्तानतरुता महाधनेनार्भे अस्ति वज्रिणाः यम् रक्षन्ति प्रचेतसो वरुणो मित्रो अर्यमा नोचित्सदभ्यते जनाः यम् बाहुते एव विप्रतिपान्ति मर्त्यम् ऋषः अरिष्टः सर्व एधते विदुर्गा विद्विषः पुरोघ्नन्ति राजान एषाम् नयन्ति दुरितातिरः सुखः पन्था अनृक्षर आदित्या सरतञ्यते नात्रावखादो अस्ति वः यम् यज्ञन्न यथा नर आदित्या ऋजुना पथा प्रवस्सधीतये नशत् सरत्नम् मर्त्यो वसु विश्वन्तोकमुतत्मना अच्छागच्छत्यस्त्रतः कथाराधामसखाय स्तोमम् मित्रस्यार्यम्णः महिप्सरो वरुणस्य मा वोघ्नन्तम् मा शपन्तम् प्रतिवोचे देवयन्तम् सुम्नैरिद्व आविवासे चतुरश्चिद्ददमानाद्बिभीयादानिधातोः न दुरुक्ताय स्पृहयेत् सम्पोषन्नध्वनस्तिरव्यम्भो विमुचो न पात् सक्ष्मादेव प्रणस्पुरः यो नः पूषन्नघो वृको दुष्येव आदिदेशति अपस्मतम् पथो जहि अपत्यम् परिपन्थिनम् मुषीवाणम् हुरश्चितम् दूरमधिश्रुते रजा त्वन्तस्य द्वया विनोघशम् सस्य कस्यचित् पदाभितिष्ठत पुषिम् आदत्तेदस्रमन्तु मः पूषन्नवो वृणीमहे येन पितरो न चोदयः अथा नो विश्वसौभगहिरण्यवाशीमत्तम धनानि सुषणाकृधि अतिनः सश्चतो नय सुगानः सुपथा कृणो पूषन्निह क्रतुम् विदः अभिसूयवसन्नयननवज्वारो अध्वने पूषन्निह क्रतुम् विदः शग्धिपूर्धिप्रयंसि च शिशीः प्रास्युदरम् पूषन्निह क्रतुम् विदः न पूषणम् मेधामसि सूक्तैरभिगृणीमसि वसूनिदस्ममीमहे कद्रुद्राय प्रचेतसे मीषुष्टमायतव्यसे वोचेमशन्तमम् हृदे यथा नो अदितिः करत्पश्वेन्द्रभ्यो यथा गवे यथा तोकाय रुद्रियम् यथा नो मित्रो वरुणो यथा रुद्रश्चिकेतति यथा विश्वे सजोषसः गाथपतिम् मेधपतिम् रुद्रञ्जलाशभेषजम् तच्छय्योः सुम्नमीमहे यः शुक्र इव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानाम् वसूः शन्नः करत्यर्वते सुगम् मेषाय मेष्ये नृभ्यो नारिभ्यो गवे अस्मे सोमश्रियमधिनिधेहि शतस्य नृणाम् महिश्रवस्तु विनृम्णम् मानः सोमपरिबाधो मारातयो जुहुरन्त आन इन्दो वाजे भज यास्ते प्रजा अमृतस्य परस्मिन् धामनृतस्य मूर्धानाभा सोमवेन आभूषन्ति सोमवेदः अग्ने विवस्वदुषसश्चित्रम् राधो अमर्त्य आदाशुषे जातवेदो वहात्वमद्या देवाङ्कुशर्बुधाः युष्टो हि दूतो असि हव्यवाहनोऽग्ने रथीरध्वराणाम् सजोरश्विभ्यामुषसा सुवीर्यमस्मे देहि श्रवो बृहत् अद्यादूतम् वृणीमहे वसुमग्निम् पुरप्रियम्
धूमकेतुम् भारुजीकम् युष्टिषु यज्ञानामध्वरश्रियम् श्रेष्ठम् यविष्ठमतिथिम् स्वाहुतम् जुष्टम् जनाय दाशुषे देवाङ्गच्छायातवेदातवेदसमग्निमीरेव्युष्टिषु स्तविष्यामि त्वामहम् विश्वस्यामृतभोजन अग्नेत्रातारममृतम् मियेच्छरिष्ठम् हव्यवाहन सुशंसो बोधिगृणते यविष्ठ्यमधुजिह्वस्वाहुतः प्रस्कण्वस्य प्रतिरन्नायुर्जीवसे नमस्यादैव्यञ्जनम् होतारम् विश्ववेदसं संहित्वा विष इन्धते स आवह पुरुहूतप्रचेतसोऽग्ने देवाम् इह द्रवत् सवितारमुषसमश्विना भगमग्निम् युष्टिषु क्षपाः कण्वासस्त्वा सुतसो मास इन्धते हव्यवाहम् स्वध्वर पतिर्ह्यध्वराणामग्ने दूतो विशामसि उषर्बुध आवह सोमपीतये देवाङ्गद्यस्वर्दृशाः अग्ने पूर्वा अनूषसो विभावसो दीदेथ विश्वदर्शतः असि ग्रामेष्वपिता पुरोहितोऽसि यज्ञेषु मानुषः नीत्वा यज्ञस्य साधनमग्ने होतारमृत्विजम् मनुष्वद्देव धीमहि प्रचेतसञ्जीरम् दूतममर्त्यम् यद्देवानाम् मित्रमहः पुरोहितोऽन्तरो यासि दूत्यम् सिन्धोरिव प्रस्वनिता स ऊर्मयोऽग्नेर्भ्राजन्ते अर्चयाः श्रुतिश्रुत्कर्णबन्धिभिर्देवैरग्ने स यावभिः आसीदन्तु बर्हिषि मित्रो अर्यमाप्रातर्यावाणो अध्वरम् शृण्वन्तु स्तोमम् मरुतः सुदानवोऽग्निजिह्वारुतावृधाः पिबतु सोमम् वरुणो धृतम् रतोऽश्विभ्यामुषसा सजूः त्वमग्ने वसूम् गृहरुद्राम् आदित्याम् उत यजास्वध्वरञ्जनम् मनुजातम् घृतपृशम् सृष्टिवानो हि दाशुषे देवा अग्ने विचेतसः तान्द्रोहिदश्वगिर्वणस्त्रयस्त्रिंशतमावह प्रियमेधवदत्रिवज्जातवेदो विरूपवत् अङ्गिरस्वन्महिव्रतप्रस्कण्वस्य श्रुधिहवम् महिकेरव ऊतये प्रियमेधा अहूषत राजन्तमद्धराणामग्निम् शुक्रेण शोचिषा घृताहवनसन्त्येमा उशुश्रुधिगिराः याभिः कण्वस्य सूनवो हवन्ते वसे त्वाञ्चित्रश्रवस्तमहवन्ते भिक्षुजन्तमाः शोचिष्के शम्भुरप्रियाग्ने हव्याय वोढ्हवे नीत्वा होतारमृत्विजम् दधिरेव सुवित्तमम् श्रुत्कर्णम् सप्रथस्तमम् विप्रा अग्ने दिविष्टिषु आत्वा विप्रा अचुच्यवुः सुतसो मा अभिप्रयाः बृहद्भा बिभ्रतो हविरग्ने मर्ताय दाशुषे प्रातर्यावणः सहस्कृतसोमपेयाय सन्ध्या इहाद्यदैव्यञ्जनम् बर्हिरासादयावसो अर्वाञ्चन्दैव्यञ्जनमग्ने यक्ष्वसहूतिभिः अयम् सोमः सुदानवस्तम्पाततिरो अह्न्यम् एषो उषा अपूर्व्याभ्युच्छति प्रियादिवः स्तुषेवामश्विना बृहत् यादस्रा सिन्धुमातरा मनोतरारयीणाम् धिया देवावसुविदा मच्यन्ते वाङ्ककुहासो जूर्णायामधिविष्टपि यद्वाम् रथो विभिष्पदात् हविषा आजारो अपाम् विपर्तिपपुरिर्नरा पिता पुटस्य दर्शनिः आधारो वामतीनान्नासत्यामतवचसा पातम् सोमस्य धृष्णुया या नः पीपरदश्विना ज्योतिष्मतीतमस्तिरः तामस्मे रासाथामिषम् आनो नावामतीना यातम् पाराय गन्तवे युञ्जाथामश्विना रथम्
अरित्रम् वाम् दिवःस्पृथुतीर्थे सिन्धूनाम् रथाः धियायुयुज्र इन्दवः दिवस्कण्वास इन्दवो वसु सिन्धूनाम् पदे स्वम् वौरिङ्कुहचित्सथः अभूदुभावु अंशवे हिरण्यम् प्रति सूर्याः व्यक्षज्जिह्वयासितः अभूदुपारमेतवे पन्था ऋतस्य साधुजा अदर्शि विश्रुतिर्दिवः तत्तदिदश्विनो रवो जरिता प्रतिभूषति मदे सोमस्य विप्रतोः वावसाना विवस्वति सोमस्य पीत्या गिरा अनुष्वच्छम् भू आगतम् युवोरुषा अनुश्रियम् परिज्मनोरुपाचरत् ऋतावनथो अक्तुभिः उभापिबतमश्विनो भानः शर्म यच्छतम् अविद्रियाभिरोतिभिः। इति प्रथमाष्टके तृतीयोऽध्यायः।